आभरणानि वज्राभरणानि वर्तन्ते। स स्वीकर्तुम् उद्घाटयितुं प्रयत्नं करोति, किन्तु नैव। किमर्थं? तत्र कुञ्चिका स्थापिता अस्ति, तालः कृतः अस्ति। तर्हि कुञ्चिका नास्ति तत्र। यदि कुञ्चिका भवति, कुञ्चिकया उद्घाट्य आभरणानि सर्वाणि तत्र धृत्वा सा गन्तुं शक्नोति, किन्तु तथा तत्र कुञ्चिका नास्ति। तर्हि यदि कपाटिकां वयं स्वीकुर्मः, भारतसाहित्यम् इति कपाटिकायां स्थित आभरणानि वयं यदि पश्यामः, रामायणं, भारतं, भागवतं, भगवद्गीता एवम् आध्यात्मिकग्रन्थाः बहवः, तान् वयम् अन्तः स्थापितवन्तः, किन्तु तत्र कुञ्चिका तालः कृतः अस्ति। संस्कृतम् इति तालः, तत्र कुञ्चिका अस्ति सम्भाषणम् इति। यदि संस्कृतसम्भाषणमिति कुञ्चिका न भवति, तर्हि समग्रग्रन्थानाम् अध्ययनं वयं कर्तुं न पारयामः। अतः यदि कुञ्चिकायाः उद्घाटनं करणीयं नाम अस्माकं मुखे संस्कृतं भवेत्, संस्कृतम् अवगच्छेम, संस्कृतं वदेम, संस्कृतं पाठयेम, संस्कृतं पठेम। अतः एतादृशचिन्तनं सम्यक् कुर्मः चेदेव वयम् अग्रे गन्तुं शक्नुमः इति। अनन्तरम् एतत्तु अस्माकं ज्ञानसागरम् अस्ति। किं किं पठनीयम् इति वदति, वयं तु भारतीयाः, अतः अस्माभिः न्यूनातिन्यूनं भगवद्गीता पठनीया। कति श्लोकाः सन्ति भगवद्गीतायाम् इति यदि चिन्तयेम, जानीमः वयं 700 श्लोकाः सन्ति। गान्धीमहात्मा प्रतिनित्यम् एकं श्लोकं पत्रे विलिख्य दर्पणस्य पुरतः लेपयित्वा दन्तधावनकरणसन्दर्भे दन्तधावनं कुर्वन् श्लोककण्ठस्थीकरणं कृत्वा दन्तधावनं समापितवान् इति वदति। यदि वर्षद्वयाभ्यन्तरे वयं समापयितुं शक्नुमः, प्रतिदिनम् एकं श्लोकं पठामः चेत्। अतः अस्माभिः प्रतिनित्यं यदि एकं श्लोकं पठेम, वर्षद्वयाभ्यन्तरे सम्पूर्णां भगवद्गीतां पठितुं शक्नुमः। न केवलं श्लोकं तात्पर्यं, तत्र बहुविधजनानाम् अत्यन्तश्रेष्ठानाम् अनुभवज्ञानां व्याख्यानमपि विद्यते। एकस्य श्लोकस्य यदि व्याख्यानं सम्यक् वयं पठेम, व्याकरणयुक्तं यदि पठेम, तर्हि वयम् अग्रे गन्तुं शक्नुमः। अतः अस्माभिः सर्वैः अपि एतादृशं चिन्तनमपि करणीयम्। अतः पठनाय संस्कृतं, पाठनाय संस्कृतमिति वयं ज्ञातवन्तः। अनन्तरं भगवद्गीतायां केवलं भगवद्गीतां पठामः चेत् पर्याप्तं वा? अस्माकं कृते रामायणमपि विद्यते। कति श्लोकाः सन्ति रामायणे? 24,000 श्लोकाः तत्र विद्यन्ते। अतः 24,000 श्लोकान् वयम् एकदा पठितुं न शक्नुमः, किन्तु कश्चन न्यायाधीशः आसीत् मम परिचितः। एकवारं तस्य गृहं गतवान्, तदा अहं ज्ञातवान् आसम्, सः पुनर्वसुनक्षत्रदिने आरम्भं कृत्वा पुनः पुनर्वसुनक्षत्र यदा आरम्भः भवति तस्मात् पूर्वदिने एव सः सम्पूर्णं रामायणं समापयति पठनम्। इत्युक्ते 24,000 श्लोकान् सः 27 दिनेषु समापयति एव। प्रतिनित्यं न्यूनातिन्यूनम् 1,000 श्लोकान् सः पठति एव। तादृशं 33 वर्षाणि सः अधीतवान् अस्ति। अतः यदि वयं प्रतिनित्यम् एकस्मिन् काण्डं स्वीकृत्य, एकस्मिन् काण्डे एकम् अध्यायं, तदा वयं यदि पठन्तः अग्रे गच्छेम, 50 श्लोकाः, 25 श्लोकाः, तर्हि अस्माकं जीवनलक्ष्यं, जीवने सर्वदा अस्माभिः एकवारं वा समग्ररामायणं समापनीयम् इति वयं लक्ष्यं स्वीकर्तुं शक्नुमः। तथा यदि महाभारतं पश्यामः चेत् 100 श्लोकाः सन्ति। अतः 100 श्लोकाः कथं पठनीयाः इत्यपि विद्यते। अतः एव अस्माकं ज्येष्ठाः वदन्ति, क्षणशः कणशश्चैव विद्याम् अर्थं च साधयेत्, क्षणत्यागे कुतो विद्या, कणत्यागे कुतो धनम् इति वदति। अतः अस्माकम् अमूल्यः समयः, एषः समयः व्यर्थः न करणीयः। यदा यदा समयः लभ्यते तदा तदा अस्माभिः सम्यक् अध्ययनं करणीयम्, अध्यापनमपि करणीयम्। अतः परस्परं सहकारं दत्वा अस्माभिः अग्रे गन्तव्यं। भगवद्गीतायां कश्चन श्लोकः अस्ति, देवान् भावयतानेन ते देवा भावयन्तु वः, परस्परं भावयन्तः श्रेयः परमवाप्नुः इति अस्ति एव तत्र मोवाप्स्यथ इति। अतः वयं परस्परं सहकारं कुर्मः। अहं किं न जानामि तद् अन्यस्मात् ज्ञातुं प्रयत्नं करोमि।
अहं किं जानामि तद् अन्यस्मै कथं पाठयामि, इतोपि अधिकेभ्यः जनेभ्यः कथं पाठयामि। वयं जानीमः यदा वयं पठामः तदा ज्ञानं किञ्चित् भवति, यदा वयं पाठयामः तदा अस्माकं ज्ञानं चतुर्गुणोपेतं पञ्चगुणोपेतं भवति। कारणं पठनाय सम्यक् पठनं करणीयं पाठनाय। अतः पाठनं यदि कुर्मः सम्यक् पठामः, न केवलं वयं पाठयामः, पाठनसमये प्रेरणया छात्रः अपि बहुविधप्रश्नान् पृच्छति। अस्माकं कल्पना एव न भवति तादृशान् प्रश्नान् बहून् छात्राः पृच्छन्ति। एतादृशप्रश्नान् ते कुर्युः, तदा एव वयम् इतोपि गभीरतया अध्ययनं कर्तुं शक्नुमः, तदा वयम् अग्रे नेतुं शक्नुमः इत्यपि मुख्यः विषयः। तथा अतः एतादृशविषयान् सर्वान् अपि वयम् अग्रे ज्ञात्वा अस्माकम् उत्तरदायित्वानुगुणम् अस्माकं कार्यम्, अस्माकं पद्धत्यनुगुणम्, अस्माकं नियमानुगुणं वयं सर्वे कार्यं कुर्मः इत्येव मुख्यः विषयः। अनन्तरम् अस्माकम् अध्ययनविषये अपि यदि एकः मासः जातः किम् अधीतवान् इति अस्माभिः चिन्तनीयं। यदि एकं वर्षं जातं तर्हि एकस्य शास्त्रस्य एकः अध्यायः वा मया समापितः वा न वा इत्यपि अस्माभिः लक्ष्यं स्वीकरणीयं। यदि लक्ष्यं न स्वीकुर्मः तर्हि वयम् अग्रे अग्रे गच्छामः, वयः गच्छति, कालः गच्छति, किन्तु अस्माकम् अध्ययनं तु अग्रे गच्छति। अतः लक्ष्यम् अत्यन्तं प्रमुखं कार्यं करोति। अतः वयं पठनाय पाठनाय च लक्ष्यं स्वीकुर्मः। अस्माकं संस्कृतभारत्याः कार्यम् अग्रे नयामः। यथा ज्ञाने धर्मः उपप्रयोगे इति वदन्ति, तथा अस्माकं राष्ट्रस्य वैभवम् इति विषयः, वैभवविषयः अस्माकमेव हस्ते अस्ति। यदि वयं सर्वे सम्भूय सम्यक् अस्माकम् उत्तरदायित्वानुगुणं श्रद्धया कार्यं कुर्मः तर्हि वयम् अग्रे गच्छामः। यदि अस्माकं कार्ये यदि कार्यं स्थगितं भवति तर्हि अस्माकं लक्ष्यमपि स्थगितं भवति। अतः वयं प्रतिनित्यम् अस्माकं ध्येयमन्त्रं स्मरन्तः सम्यक् बहूनि पुस्तकानि पठामः। वयं संस्कृतभारत्यां कति पुस्तकानि सन्ति इति वयं जानीमः। एतावत्पर्यन्तं 350 पुस्तकानि वर्तन्ते। तर्हि सम्भाषणसन्देशः इत्यपि मासपत्रिका अपि वर्तते, एवमेव भिन्नभिन्नमासपत्रिकाः अपि सन्ति। अतः अवश्यं वयं कार्यकर्तारः सर्वेपि सम्भाषणसन्देशमासपत्रिकायाः ग्राहकाः भवेम। प्रति मासे प्रथमाक्षरतः अन्तिमाक्षरपर्यन्तम् अवश्यं पठामः। तथा पठामः चेत् अस्माकमपि ज्ञानं वर्धते। तत्र भिन्नभिन्नविषयाः सन्ति। प्रत्येकस्मिन् राज्ये प्रत्येकस्मिन् प्रदेशे किं किं चलति इत्यपि तत्र वार्ताः भवन्ति। अनन्तरं तत्र भिन्नभिन्नविषयाः सन्ति। अतः ज्ञानवर्धनं कर्तुं शक्नुमः। एवमेव अस्माकं संस्कृतवाङ्मयं पश्यामः चेत् तत्रापि संस्कृतभारतीद्वारा मुद्रितवाङ्मयेषु पुस्तकेषु केवलं कथापुस्तकानि एव 50 अधिकपुस्तकानि सन्ति। व्याकरणसम्बद्धपुस्तकानि 40 अधिकपुस्तकानि सन्ति। जीवनचरितानि 15 अधिकपुस्तकानि सन्ति। एवमेव स्पर्शकथाः डिटेक्टिव् नावल्स् तानि अपि सन्ति। धारावाहिकाः अपि सन्ति। एवं बहुविधपुस्तकानि सन्ति। अतः प्रत्येकस्मिन् सप्ताहे एकं पुस्तकं मया क्रेतव्यं। यतः संस्कृतभारत्याः पुस्तकानि अत्यन्त अल्पमूल्यानि, योग्यानि, सुन्दराणि, रम्याणि च। अतः तानि पुस्तकानि स्वीकृत्य सप्ताहाभ्यन्तरे तत् पुस्तकं समापनीयम्, अग्रे अन्यपुस्तकं स्वीकरणीयं। तदा वयं लक्ष्यं स्वीकृत्य सम्यक् पुस्तकानि अपि पठामः चेत् वयमपि पठामः। अनन्तरम् अस्माकं लक्ष्यं विद्यते संस्कृतेन कथनं, न केवलं तत् पर्याप्तं, संस्कृतेन लेखनमपि चिन्तनीयं, संस्कृतेन चिन्तनमपि करणीयं। संस्कृतेन लेखनं सहजतया अस्माकम् अधिकानाम् अभ्यासः न भवति। मातृभाषया लिखेम, मातृभाषया चिन्तयेम। अतः यदि संस्कृतेनैव चिन्तनं कुर्मः, संस्कृतेनैव लिखामः, अस्माकं भाषाज्ञानमपि वर्धते। अतः अस्माभिः सर्वैः यदि शक्यते चेत् संस्कृतभारती मुद्रां करोति वा न वा इति द्वितीयः विषयः। अस्माकं पक्षतः कथापुस्तकं मया लेखनीयम्, अथवा स्पर्शकथा इति पुस्तकं लेखनीयम्, अथवा धारावाहिकारूपेण किमपि मया लेखनीयम्, अथवा कस्यापि जीवनचरितं मया परिवर्तनं करणीयं, भाषान्तरं करणीयं। मराठीभाषया सन्ति तद् एकं पुस्तकं स्वीकृत्य सरलभाषया आदौ लिखेम, तदनन्तरं किञ्चित् भाषायाः वर्धनं कुर्वन्तः अग्रे गच्छेम।
एवं वयं लक्ष्यसाधनकरणाय लक्ष्यं स्वीकृत्य सम्यक् संस्कृतभारत्या प्रकाशितस्य साहित्यस्य सदुपयोगं कुर्मः चेत् अस्माकं भाषाज्ञानं विज्ञानं सर्वमपि वर्धते, वयं लक्ष्यपूर्णमपि कर्तुं शक्नुमः इत्येव मम विशेषनिवेदनम्। अतः वयं सर्वे प्रतिनित्यं पठामः, प्रतिनित्यं पाठयामः, संस्कृतभारत्याः उत्तरदायित्वं यत् वर्तते तदनुगुणं कार्यं कुर्मः। कार्यं संस्कृतभारत्याः रथं वयम् अग्रे नयामः। वयमेव रथसारथिनः, अस्माकं समीपे एव रथं विद्यते, अतः रथस्य अग्रे चरणम् इति यद् विद्यते तद् अस्माकमेव हस्ते अस्ति। अतः रथस्य